लघु सिद्धांत भागः अत्रोच्यते इत्यारभ्य पूर्वपक्षस्य आधारेण सिद्धान्तः आचार्यैः उपपाद्यते। तत्र सर्वप्रथमं वाक्यार्थज्ञानस्य मोक्षहेतुत्वं न भवितुमर्हति, तत् शास्त्रविरुद्धं भवति इति उपपादयन्ति। तत् कथम् इति सर्वप्रथमम् आलोकयामः। अत्रोच्यते इत्यारभ्य अत्रोच्यते यदुक्तम् अविद्यानिवृत्तिरेव मोक्षः सा च ब्रह्मविज्ञानादेव भवतीति तदभ्युपगम्यते। अविद्यानिवृत्तये वेदान्तवाक्यैः विधित्सितं ज्ञानं किं रूपम् इति विवेचनीयम्। किं वाक्यार्थज्ञानमात्रम् उत तन्मूलकम् उपासनात्मकं ज्ञानमिति। न तावद् वाक्यजन्यं ज्ञानं तस्य विधानमन्तरेण अपि वाक्यादेव सिद्धेः तावन्मात्रेण अविद्यानिवृत्त्यनुपलब्धेश्च। न च वाच्यं भेदवासनायाम् अनिरस्तायां वाक्यम् अविद्यानिवर्तकं ज्ञानं न जनयति। जातेऽपि सर्वस्य सहसैव भेदज्ञानानिवृत्तिः न दोषाय। चन्द्रैकत्वे ज्ञातेऽपि द्विचन्द्रज्ञान अनिवृत्तिवत् अनिवृत्तमपि छिन्नमूलत्वेन बन्धाय न भवति इति। सत्यां सामग्र्यां ज्ञान अनुत्पत्त्यनुपपत्तेः सत्यामपि विपरीतवासनायाम् आप्तोपदेशलिङ्गादिभिः बाधकज्ञानोत्पत्तिदर्शनात् अविद्यानिवृत्तिरेव मोक्षः इत्येवं रूपेण पूर्वपक्षिभिः उपपादितः। अविद्यानिवृत्तिः नाम अज्ञाननिवृत्तिः। अज्ञानस्य निवृत्तिः ज्ञानेन भवति। ज्ञानं ब्रह्मज्ञानं, तज्ज्ञानं वाक्यात् भवति। अयमात्मा ब्रह्म तत्त्वमसि इत्यादि, अहं ब्रह्मास्मि इत्यादि यत् श्रुतिवाक्यं वर्तते तद्वाक्यस्य अर्थज्ञानं भवति चेत् सर्वं खल्विदं ब्रह्म इत्याकारकं स्वरूपज्ञानमायाति। तेन अज्ञानं नष्टं भवति, अविद्या निवृत्ता भवति। यद्यपि च ज्ञानविरोधी अज्ञानम्, अज्ञानविरोधी ज्ञानम् इति तु वयं सर्वेपि जानीमः एव। घटज्ञानं घट अज्ञानस्य विरोधी। एतावत्पर्यन्तम् उपनेत्रं न ज्ञातं चेत् इदम् उपनेत्रम् इत्येवं रूपेण परिचयः दीयते चेत् अनन्तरम् उपनेत्रविषयकम् अज्ञानं न तिष्ठति। अज्ञानम् अवगतं ज्ञानेन। अतः ब्रह्मज्ञानम् आगतं चेत् ब्रह्मविषयक अज्ञानं यदासीत् एतावत्पर्यन्तम् अहं त्वं एषः सः इत्यादि तज्ज्ञानं गतमेव। अतः ब्रह्मविज्ञानात् अविद्यानिवृत्तिर्भवति। यतोहि अविद्यानिवृत्तिरेव मोक्षः। सत्यम्, अविद्यानिवृत्तिः मोक्षः, तत् ब्रह्मविज्ञानात् भवति, अभ्युपगम्यते। अविद्यानिवृत्तिः मोक्षश्चेत् अविद्यानिवृत्तिः कस्मात् भवति इति श्रुतिः विधानं करोति। ज्ञानात् भवति।
ज्ञानात् अज्ञानस्य निवृत्तिः। तर्हि तद् ज्ञानं किं रूपम्? अस्मत्कृते ज्ञानात् अज्ञाननिवृत्तिः न भवति इत्येतस्मिन् विषये विरोधः एव नास्ति। अत एव वदन्ति तदभ्युपगम्यते। किमभ्युपगम्यते? अविद्यानिवृत्तिः ज्ञानात् भवति। ब्रह्मविज्ञानात् ब्रह्मविषयक अज्ञानं निवर्तते। समीचीनम्। परन्तु कीदृशात् ज्ञानात्? नाम अविद्यानिवृत्त्यर्थं यत् विहितं ज्ञानं वर्तते तद् ज्ञानं किं रूपं ज्ञानम्? वाक्याद् वाक्यार्थरूपज्ञानं तु न भवेत् इत्येतदर्थं वदन्ति। यत् ज्ञानात् भवति ज्ञानम् इति चेत् वाक्यार्थज्ञानं, वाक्यार्थज्ञानात् मोक्षः इत्युक्तं खलु। तत्त्वमसि इत्यादि वाक्यार्थज्ञानात् मोक्षः इति। तादृश तत्त्वमसि इति वाक्यार्थज्ञानात् मोक्षो न भवति। यतोहि तत्र विधित्सितं ज्ञानं यद् अयमात्मा ब्रह्म, सर्वं खल्विदं ब्रह्म, अहं ब्रह्म अस्मि, तत्त्वमसि इत्यादि वाक्यैः यत् विहितं ज्ञानं वर्तते तद् ज्ञानं घटपटादि ज्ञानवत् न। तद् ज्ञानम् उपासनात्मकं ज्ञानमेव। तत्त्वङ्गीक्रियते। ज्ञानात् अज्ञानस्य निवृत्तिः, ब्रह्मविषयक अज्ञानस्य निवृत्तिः ब्रह्मज्ञानात् भवति, नाम ब्रह्म उपासनात् भवति इति वक्तव्यम्। अतः पृच्छन्ति अज्ञाननिवृत्तये विधित्सितं ज्ञानं किं रूपम्? तद्विवेचनीयं प्रथमम्। तत् वाक्यात् वाक्यार्थज्ञानरूपं न भवति। वाक्यात् वाक्यार्थज्ञानमात्रं न। वाक्यश्रवणेन बोधो भवति, तादृशज्ञानेन न हि ब्रह्मज्ञानमायाति, तादृशज्ञानेन न हि मोक्षः लभ्यते। अतः स्पष्टयन्ति किं वाक्यात् वाक्यार्थज्ञानमात्रम् उत उपासनात्मकं ज्ञानम्। उत इति चेत् अथवा इत्यर्थः। अथवा उपासनात्मकं ज्ञानं वाक्यात् वाक्यार्थज्ञानरूपं वा उपासनात्मकं वा इति विकल्पं करोति। वाक्यात् वाक्यार्थज्ञानरूपं तु न भवितुमर्हति। वाक्यात् वाक्यार्थज्ञानेन मोक्षो न भवति। कतिवारम् अस्माभिः तत्त्वमसि इति वाक्यं श्रुतं, कतिवारम् अस्माभिः अहं ब्रह्मास्मि इति वाक्यं श्रुतं, कतिवारम् अस्माभिः सर्वं खल्विदं ब्रह्म इत्याकारकं वाक्यं श्रुतं। तदर्थावबोधः अपि भवति। सरलं वाक्यं तत् त्वमसि अहं ब्रह्मास्मि, अयमात्मा ब्रह्म, सर्वं खल्विदं ब्रह्म। वाक्यस्य बोधो न भवति वा? भवत्येव। सामान्य संस्कृतज्ञानेनैव तद्बोधो भवति। मास्तु व्याकरणादि अध्ययन अनन्तरमेव तद्वाक्यादीनाम् अर्थावलोकनं करोति चेदपि स्पष्टप्रतिपत्तिस्तु भवत्येव। तेन किं मोक्षो भवति? न। अतः पृच्छन्ति वाक्यात् वाक्यार्थज्ञानमात्रम् अथवा तन्मूलकम् उपासनम्। नाम वाक्यात् वाक्यार्थज्ञानात् प्राप्यमानं यत् अनुभवात्मकं ज्ञानं वर्तते तस्य उपासनं, तस्य निरन्तरमनुसन्धानम्। अयम् आत्मा ब्रह्म इत्याकारकेण वाक्येन प्राप्तस्य ज्ञानस्य आधारेण आत्मतत्त्वस्य सततं चिन्तनं करोति चेत् मोक्षो भवति। न तु केवलं अर्थज्ञानेन एकवारं ज्ञानं भवति चेत् तेन मोक्षो न भवति। एवं चेत् सर्वेपि मुक्ताः भवेयुः। अतः किं ज्ञानमेतत्? उपासनात्मकं वा वाक्यार्थज्ञानमात्रं वा यत् तत्र प्रथमं तु न भवितुमर्हति। क्यों? न तावत्
वाक्यजन्यं विज्ञानं वाक्याद् वाक्यार्थजन्यं विज्ञानं यद्वर्तते तत् तत्र विधीयते इति तु न। कुतः? तस्य विधानमन्तरेणापि वाक्यादेव सिद्धेः। वाक्य का अर्थ आप समझ लीजिए, ऐसा विधान करने का, विधि करने का भी जरूरत नहीं है। केवलं वाक्यात् वाक्यार्थ ज्ञानं तत्तु वाक्य श्रवणात् स्वतः एव भवति। वाक्यात् वाक्यार्थ ज्ञानं प्राप्नोतु इति वक्तव्यं न भवति। तत्त्वमसि इति वाक्यानां श्रवणेन स्वतः एव अर्थबोधो भवति। अतः वाक्यात् वाक्यार्थ ज्ञानं तु न विधीयते। ब्रह्म वेद ब्रह्मैव भवति इति किमर्थं वक्तव्यम्? त्वं ब्रह्मैव भवसि, अतः ब्रह्म वेद ब्रह्म जानातु इति तस्य विधानस्य अपेक्षा नास्ति। अतः वदन्ति विधानम् अन्तरेणापि, विधानम् अन्तरेण, विधानं विनैव। तस्य विधानम् अन्तरेणापि वाक्यादेव सिद्धेः। तस्य वाक्यार्थज्ञानस्य विधानमन्तरेणैव विधि वाक्यं विहायैव अर्थज्ञानसिद्धेः अर्थबोध उपपत्तेः इत्यर्थः। अतः स्पष्टयन्ति न तावन्मात्रेण अविद्यानिवृत्त्युपलब्धेश्च। तावन्मात्रेण अविद्यानिवृत्तिः अपि न भवति। केवलं वाक्याद् वाक्यार्थज्ञानं प्राप्नोति, तेन अविद्या न निवर्तते। सर्वं ब्रह्म इति ज्ञातवान् चेत् तेन अविद्यानिवृत्तिर्न भवति। सर्वं ब्रह्म इत्याकारकं सततम् अनुसन्धानं कुर्यात्, उपासनं कुर्यात्। यः सर्वं ब्रह्म इति जानाति तेन मोक्षो न भवति। यः सर्वं ब्रह्म इत्येवं रूपेण ज्ञात्वा तस्य अनुसन्धानं करोति तत्कृते मोक्षो भवति। अतः स्पष्टयन्ति तावन्मात्रेण अविद्यानिवृत्त्युपलब्धिः अपि न च न भवितुमर्हति। यतोहि अनाद्यविद्या संचित पुण्य पाप रूप प्रग्रहणात् विद्यमानः विद्यमानम् इदम् अज्ञानात्मकम्। तद् अज्ञानं तु एवं तु भवितुमेव नार्हति तात्पर्यम्। तावन्मात्रेण अविद्यानिवृत्त्यनुपपत्तेश्च विधानमन्तरेणापि वाक्यादेव सिद्धेः। उसके लिए विधान करने का भी जरूरत नहीं है। आप वाक्यात् वाक्यार्थ ज्ञान को जान लीजिए। तत्त्वमसि श्वेतकेतो अयमात्मा ब्रह्म इति विधानस्यापि आवश्यकता नास्ति। अतः कारणद्वयं वदति। यदि वाक्यार्थज्ञानादेव मोक्षः तर्हि तस्य विधानस्य आवश्यकता नास्ति। एकं कारणं। द्वितीयं कारणं केवलं वाक्यार्थज्ञानेन अविद्यानिवृत्तिः अपि न भवति। अतः अत्र विधित्सितं ज्ञानम् उपासनात्मकं ज्ञानमेव, न तु सामान्यं ज्ञानम् इत्यवशिष्टं इति अवगतं भवति। न च वाच्यं भेदवासनायाम् अनिरस्तायां वाक्यम् अविद्यानिवर्तकं विज्ञानं न जनयति। सत्यं तस्मात् तु न भवति, परन्तु वाक्यार्थज्ञानात् अविद्यानिवृत्तिः तदानीमेव भवति यदि भेदवासना वर्तते, तदानीं न भवति। अज्ञानस्य कृते कारणं किम्? अविद्यायाः कृते कारणं किम्?
भेदवासना। यदि भेदवासना न निरस्ता तर्हि वाक्यार्थज्ञानेन मोक्षो न भवति। अतः स्पष्टयन्ति भेदवासनायाम् अनिरस्तायां वाक्यम् अविद्यानिवर्तकं न भवति, अविद्यानिवर्तकं ज्ञानं न जनयति इति न च वाच्यं तत्र अन्वयः। वाक्यात वाक्यार्थ ज्ञान तो हो गया, परंतु इस आदमी को जब तक भेदवासना है तब तक तो नहीं होगा। संस्कृतस्य सामान्यं ज्ञानं वर्तते, शिक्षा व्याकरण छंदादि सहितं च अध्ययनं कृतवान्, अतः वाक्यार्थ ज्ञानं तु स्वतः एव भवति। भवति चेदपि मोक्षो न भवति खलु, चेत् भेदवासना अस्ति अतः न भवति। अतः वदन्ति भेदवासनायाम् अनिरस्तायां न च शक्यम् अविद्या निवर्तकं ज्ञानं तत् न जनयति। जातेऽपि सर्वस्यैव सहसैव भेदज्ञान अनिवृत्तिः न दोषाय। तो भेदवासना निरस्ता भवति चेदपि सर्वाः अपि भेदवासनाः निरस्ताः न भवन्ति। सर्वम् अज्ञानं निवृत्तं भवति वा? हमें क्या नहीं मालूम है, ये सब नित्य नहीं है। ऐसा घर मठ मंदिर, मेरा गांव उनका गांव, ये सब तो नित्य है क्या? नहीं है। ये तो हमारे लिए थोड़ा दिन के लिए है, ऐसा ही हम समझते हैं। समझते हुए भी इस विषयों में हमारा रस निकलता नहीं है। हम पूरे उसमें ही पड़े रहते हैं। अतः स्पष्टयन्ति सहसैव भेदज्ञानं न निवर्तते। सहसैव भेदज्ञानं न विवर्तते इति तु न दोषाय, क्योंकि सर्वेषाम् अज्ञानं सर्वदैव सहैव एकदैव भवेत् इत्यपि तु नास्त्येव। यदा यस्य अविद्या संबंधः नास्ति तदा तत्कृते एतत् ज्ञानम् अतः सर्वस्य सहसैव भेदज्ञान अनिवृत्तिः भवति चेदपि दोषो नास्ति। अतः अत्र अविद्यानिवर्तकं ज्ञानम् अस्ति, तथापि भेदवासना अस्ति, अतः अज्ञानं न गतम्। भेदज्ञानम् अस्ति चेदपि, भेदज्ञानं न निरस्तं चेदपि सर्वस्यैव ब्रह्मज्ञानं न निवृत्तम्, अतः मोक्षो न भवति। यावत्पर्यन्तं सर्वस्यैव ब्रह्मज्ञानं न भवति तावत्पर्यन्तं तु न। कथं यद्यत् तत्कृते एकं दृष्टान्तं दर्शयति। किं वयं लोके आकाशे चन्द्रः एक एव वर्तते इति न जानीमः, एक एव सूर्यः वर्तते इति न जानीमः। किं जानीमः एव। ज्ञात्वापि रात्रौ एकं शिशुम् आहूय मात्रा स्वशिशुम् आहूय माता दर्शयति, अंगुली अवष्टं कृत्वा एवं करोतु पश्यतु आकाशे चन्द्रद्वयस्य दर्शनं भवति। चन्द्रद्वयस्य ज्ञानम् अज्ञानम् इति तु सा जानात्येव। ज्ञात्वापि वयमेव
दर्शयति इति किं वयमपि चन्द्रः एक एव वर्तते इति ज्ञात्वापि कदाचित् एवं कृत्वा द्विचन्द्रस्य दर्शन लिप्सया लालसा भवति अतः एवं कृत्वा पश्यामः। गुरुः एक एव इति तु जानीमः, भगवान् एक एव इति तु जानीमः, तथापि दिव्यमङ्गलविग्रहरूपेण विद्यमानस्य तस्य भगवतः बहु रूपेण द्रष्टव्यमिति कृत्वा एवम् अङ्गुलीं कृत्वा पश्यामः। भगवतः बहु स्वरूपादिकं विविधं दर्शनम्, एवं विविधं दर्शनं तदीयं बहुस्वरूपं द्रष्टव्यमिति कृत्वैव दर्पणस्य आवारकं निर्माय तादृशदर्पणमन्दिरं निर्माय तदन्तः प्रविश्य सर्वत्रापि भगवतः एव दर्शनं कुर्मः। किं वयम् एक एव भगवान् इति न जानीमः? एक एव भगवान् इति ज्ञात्वापि मत्स्यकूर्म रामकृष्णादिरूपेण दश अवताररूपेण वासुदेव संकर्षणादिस्वरूपेण व्यूहस्वरूपेण केशवादिरूपेण लक्ष्मीनारायण नरनारायण मदनमोहन राधारमण गोपीनाथादिरूपेण बहुधा वयम् आलोकनं कुर्मः। सः सर्वोऽपि एक एव इति तु जानीमः एव। एकमेव स्वरूपम् एक एव सः इति विज्ञाय अपि यथा अङ्गुल्यवष्टम्भं कृत्वा द्विचन्द्रज्ञानं भवति, एवं बहुधा दर्शन तदीय वैभव आलोकन दृष्ट्या रामकृष्णादिरूपेण स्वरूपावलोकनम् अध्ययनं पारायणम् उपपादनं कथा वार्ता सर्वं भवत्येव खलु। अतः स्पष्टयति ज्ञातेऽपि द्विचन्द्रज्ञान अनिवृत्तिवत्। ज्ञातेऽपि द्विचन्द्रज्ञानं तु न निवृत्तम् अस्त्येव, दर्शयत्येव एवम्। भगवत्स्वरूप एकज्ञानम् आगतं चेत् तर्हि लक्ष्मीनारायण लक्ष्मी हयग्रीवादिरूपेण वा अन्यान्यरूपेण वा मत्स्यादिरूपेण वा विद्यमानस्वरूपज्ञानं भेदज्ञानम् अपगतं भवति वा? भवत्येव। अतः स्पष्टयति द्विचन्द्रज्ञानादिकं यथा निवृत्तं न भवति सहैव भवति, तद्वत् ब्रह्म एकमेव इत्येवं रूपेण आत्मैकत्वविज्ञानं वर्तते चेदपि तत् मूलं न छिन्नम्, अतः तादृशमेव ज्ञानम् अनुवर्तते। अनिवृत्तमपि छिन्नमूलत्वेन बन्धाय न भवति। यद्यपि भेदज्ञानं निवृत्तं नास्ति, भेदज्ञानमस्ति, तथापि मूलं तु छिन्नं खलु। किं मूलं छिन्नं नाम भेदज्ञानं छिन्नं नाम अद्वैतज्ञानम् आगतम्, आत्मैकत्वविज्ञानम् अभूत्। एवं रूपेण आत्मैकत्वविज्ञानस्य स्पष्टरूपस्य तस्य विद्यमानत्वादेव हेतोः तत् बन्धाय न भवति। मठमन्दिरादिषु गुरवः वर्तन्ते, चेष्टाः भवन्ति, तेषां कृते क्लेशो न भवति। बहुधा अन्यत्र अत्र तत्र गच्छन्ति चेदपि तेषां कृते अनुभवसरणेः विद्यमानत्वात् ते व्यग्राः न भवन्ति, भ्रष्टाः न भवन्ति, अन्यान्यमार्गे न गच्छन्ति। तथापि शिष्यं तु नोदयन्त्येव। किमिति? भवता तु एवं न कर्तव्यम्, अत्र न गन्तव्यम्, अत्र न गन्तव्यम्, अत्र एवं न कर्तव्यम्, एतदेव कर्तव्यम् इति नियमनं कुर्वन्ति। किमर्थमिति चेत् एतेषां कृते तादृश अनुभवराशेः अभावात् कदाचित् एते पतिताः भवेयुः इति भीतिः। अतः सब्रह्मचारिणां कृते नियमो भवति, प्राप्त अनुभवानां कृते तादृशः नियमः न भवति। गृहे मातापित्रोः विद्यमानः एव नियमः न हि कदापि बालस्य कृते
छात्र विद्या शिशोः न भवति। शिष्यपेक्षया तु पितॄणां ज्येष्ठानां कृते तु बहुत्र अवकाशः भवति। अतः सर्वोपि नियमः तेषां कृते स्वी उपात्तः न भवति, प्रतिबन्धाय न भवति। एवम् अत्रापि अविद्या तु न निवृत्ता, तथापि मूलं छिन्नम्, अतः बन्धाय न भवति। एते प्रपञ्चं कीदृशमिति तु जानन्ति, अतः एते प्रपञ्चे कुत्रापि मार्केट् मध्ये गच्छन्ति चेदपि एतेषां कृते तु क्लेशो न भवति। यतोहि एते पतिताः न भवन्ति, एते दुराचारिणः अनाचारिणः न भवन्ति, अतः ते गन्तुं शक्नुवन्ति। येषां कृते आकर्षणं भवति, येषां कृते तादृशः क्लेशः भवति, तादृशैः न गन्तव्यम्। स एव नियमः। अतः अनिवृत्तमपि छिन्नमूलत्वेन बन्धाय न भवति। सत्यां सामग्र्यां ज्ञान अनुत्पत्त्यनुपपत्तेः सत्यामपि विपरीतवासनायाम् आप्तोपदेशलिङ्गादिभिः बाधकज्ञानोत्पत्तिदर्शनात्। सामग्री अस्ति चेत् ज्ञानं तु भवत्येव। सामग्री वर्तते तथापि कार्यं न भवति इति तु नास्त्येव। सकल सामग्री सत्वे व्यापार सत्वे कार्यं तु भवत्येव। घट निर्माणार्थम् अपेक्षित सकल सामग्री समुदयः अस्ति चेत् किं कार्यं न भवति? भवत्येव। तत् कदापि प्रतिबद्धो न भवत्येव। अतः सत्यां सामग्र्यां ज्ञान अनुत्पत्त्यनुपपत्तेः, सामग्री अस्ति चेत् ज्ञानं तु भवत्येव। ज्ञानं तु सामग्री तु शब्दः। कः शब्दः? अयमात्मा ब्रह्म, तत्त्वमसि, अहं ब्रह्मास्मि इत्यादि एव वाक्यं सामग्री। तादृशवाक्यमपि श्रुतं, वाक्यस्य अर्थः अपि व्याकरणादिबलस्य विद्यमानत्वात् अङ्गबलस्य विद्यमानत्वात् बोधोऽपि भवति। अतः बोधः न भवति इति वक्तुं न शक्यते। नाम ब्रह्म एकज्ञानम् अभूत् इत्यर्थः, आत्मैकत्वविज्ञानं भवत्येव इत्यर्थः। सत्यामपि विपरीतवासनायाम् आप्तोपदेशलिङ्गादिभिः बाधकज्ञान उत्पत्तिदर्शनात्। विपरीतवासना अस्ति चेत् आत्मैकत्वज्ञानम् अस्ति चेदपि तो बाधकज्ञानं तु जायते एव, नाम भेदज्ञानं तु जायते एव इत्यर्थः। वासना छिन्ना चेदेव मोक्षो भवति। वासना पूर्णरूपेण न छिन्ना चेत् तत् मोक्षाय न भवति। अतः वाक्यार्थज्ञानमेव नाभूत् इति तु न वक्तव्यम्। यथा वाक्यार्थज्ञानं भवति चेदपि अनन्तरमपि भेदज्ञानम् अनुवर्तते, तद्वत् अत्रापि सामग्री अस्ति, अतः ज्ञानमुत्पन्नं। बाधकज्ञानं वर्तते, अतः अज्ञानम् अनुवर्तते, भेदज्ञानम् अनुवर्तते। अज्ञानस्य विद्यमानत्वात्, कुतः? विपरीतवासनायाः सत्त्वात्। यद्यपि आप्तोपदेशः अस्ति, सः भेदज्ञानं नित्यं न इत्यपि जानाति, प्रपञ्चः नित्यः न मिथ्याभूतः इत्यपि जानाति, आप्तानामेव उपदेशोऽस्ति,
तथापि बाधकज्ञान उत्पत्ति दर्शनात् बाधकज्ञानं तु जायते एव। अत्र इयं न शुक्तिः इदं रजतमेव इत्येवं रूपेण उपपादितम्, आप्तेनैव उक्तम्। तथापि तत्कृते परस्ताद्दिने आगत्य तत्र तिष्ठति तर्हि पुनः तत्कृते रजतभ्रमः एव भवति। कल तो इन्होंने बोला था, समझे थे, तो भी आज उसी विषय में फिर होता है। क्यों होता है? क्योंकि कल जो अज्ञान निवृत्त हुआ था, उस अज्ञान निवृत्ति का आज अनुवर्तन नहीं है। और आज भी फिर सामग्री नहीं होने के नाते फिर वैसा ही अज्ञान होगा। अतः बाधज्ञान उत्पत्ति ही भवत्येव तत्रापि आप्तोपदेशलिङ्गादिभिः सत्यामपि विपरीत वासनायाम्। एवं पुनः आक्षेपे सति तदानीं वक्ति सत्यं, परन्तु अविद्यानिवृत्तिः मोक्षः इत्युच्यते खलु। तत्र वासना वर्तते तथापि अज्ञानम् अनुवर्तते इति चेत् तदानीम् अज्ञाननिवृत्तिः एव नाभूत् इत्यर्थः। यतोहि अज्ञानं तदानीमेव निवर्तते तस्य मूलं गच्छति चेत्। मूलं किं? विपरीतवासना। विपरीतवासना अस्ति चेदेव अज्ञानं निवृत्तं न भवति, तथैव अनुवर्तते इति भवतापि स्वीकृतम्। अतः स्पष्टयति सत्यपि वाक्यार्थज्ञाने अनादिवासनया मात्रया भेदज्ञानम् अनुवर्तते इति भवता न शक्यते वक्तुम्। भेदज्ञानसामग्र्याः अपि वासनायाः मिथ्यारूपत्वेन ज्ञानोत्पत्त्यैव निवृत्तत्वात्। आपका भवतां सिद्धान्तानुगुणं ज्ञानम् अज्ञाननिवृत्त्या भवति, अज्ञानं ज्ञानेन निवर्तते, ज्ञानं वाक्यात् जायते चेत् तदानीम् अज्ञानं निवृत्तम् इत्येव वक्तव्यम्। न अज्ञानं न निवृत्तं यद्यपि तथापि वासना एवमेव वर्तते इति चेत् कुतः? अनादिवासना। अनादिवासना वर्तते एवमेव इति चेत् यत् अज्ञानं न निवृत्तम् इत्येव अर्थः। अज्ञानं निवृत्तम् इति चेत् नाम भेदज्ञानं नष्टम् इति चेत् भेदज्ञानं नष्टम् इति चेत् कोऽर्थः? सर्वोऽपि नष्टः, आत्मैकत्वविज्ञानमेव वर्तते। ब्रह्म अपेक्षया भिन्नं सर्वं नष्टं चेत् भेदवासनारूपा या वर्तते सामग्री सापि ब्रह्म भिन्ना एव खलु। सर्वं नष्टं चेत् वासनापि नष्टा एव भवेत्। वासना एका वर्तते चेत् सर्वं नष्टं न भवति। तो ब्रह्म भिन्नस्य सर्वस्यापि नाशः इति वक्तुं न शक्यते। ब्रह्म भिन्नस्य सर्वस्यापि नाशः इति चेत् वासनापि नष्टा एव भवेत्। तर्हि वासना नानुवर्तते चेत् कथम् अज्ञानम् अनुवर्तते इति वक्तुं शक्यते? पश्यतु, सत्यपि वाक्यार्थज्ञाने अनादिवासनया मात्रया भेदज्ञानम् अनुवर्तते इति भवता न शक्यते वक्तुम्। अनादिवासनया मात्रया भेदज्ञानम् अनुवर्तते इति वक्तुं न शक्यते। किमर्थं? भेदज्ञानमात्रया अपि वासनायाः
पश्यतु वासनापि मिथ्याभूता एव प्रपञ्चः मिथ्या ब्रह्म एकमेव सत्यं ब्रह्मज्ञानम् आगतं चेत् तद्भिन्नं सर्वं मिथ्या प्रपञ्चे सर्वं मिथ्या चेत् भेदज्ञानमपि मिथ्या खलु वासना अपि मिथ्या खलु वासना अनुवर्तते चेत् सर्वं मिथ्या इत्येव न भवति अतः स्पष्टयति मिथ्यारूपायाः तस्याः अनिवृत्तौ निवर्तकान्तराभावात् कदाचिदपि न अस्याः वासनायाः निवृत्तिः ज्ञानोत्पत्तिरभूत् तथापि वासना अनुवर्तते इति चेत् पुनः ज्ञानं तु न भवत्येव खलु ज्ञानं तु अभूत् तर्हि वासना निवृत्तिरेव न भवति वासना एवमेव भवति इत्यर्थः तो मोक्ष एव न भवति मुक्तः इति उच्यते चेदपि वासना अनुवर्तते इति कथं वा वक्तुं शक्यते अतः स्पष्टरूपेण पृच्छन्ति ज्ञानमुत्पन्नं चेत् सर्वं नष्टं यतोहि सर्वं मिथ्या तर्हि अज्ञानमपि नष्टमेव भवेत् वासनापि नष्टा एव भवेत् वासना एका अनुवर्तते चेत् तर्हि वासना एका सत्या इति भवति पुनः तदपि नष्टमेव भवति इति चेत् अतः वदति अनिवृत्तौ निवर्तकान्तराभावात् यदि तदपि न निवर्तते इत्युच्यते तर्हि अन्यत् निवर्तकं तु नास्ति अज्ञानस्य निवर्तकम् अन्यत् वासनायाः निवर्तकम् अन्यत् इति वक्तुं शक्यते वा न अतः ज्ञानम् आगतं चेत् अज्ञानं निवृत्तम् इत्येव भवतापि उच्यते एवं रूपेण विद्यमानत्वात् वास अतः स्पष्टयन्ति अनिवृत्तौ निवर्तकान्तराभावात् वासनायाः निवर्तकम् अन्यत् किमपि नास्ति एवं न अविद्यमानत्वात् न अस्याः वासनायाः निवृत्तिः कदाचिदपि वासनायाः निवृत्तिरेव न भवति कदा सर्वदा वासना अनुवर्ता एव भवति नाम सर्वदा मिथ्याज्ञानं भेदज्ञानम् अनुवर्तते एव इत्यर्थः अभेदज्ञानेनापि भेदज्ञानं पूर्णरूपेण नष्टं न इति तात्पर्यमायाति नाना तथापि वासनाकार्यं भेदज्ञानं छिन्नमूलम् अथ च अनुवर्तते इति बालिशभाषितम् वासना अस्ति चेदेव भेदः तथा वासना अस्ति तथापि भेदज्ञानं छिन्नमूलम् अनुवर्तते इत्येवं रूपेण उच्यते चेत् तत् बालिशभाषितम् छोटे बच्चे बात करते हैं ना वैसा हो गया क्योंकि एक साथ में है तो भी उसका मूल नहीं है ऐसे कैसे बोल सकते हैं या तो मूल नहीं है ऐसा बोलना या तो साथ में नहीं है ऐसा बोलना अतः भेदज्ञानस्य निवृत्तिः वासना याः सामग्र्याः सत्यामपि अनुवर्तते एव सत्य विद्यमानत्वात् अनुवर्तते एव इत्येवं रूप अनुवर्तते एव इत्येवं रूपेण उपपादनं योग्यं न भवति प्रत्युत बालिशभाषितमेव भवति न अस्ति खलु चन्द्रः एकः इति ज्ञानं नास्ति वा आत्मैकत्वज्ञानमस्ति चन्द्र एक इति ज्ञानमस्ति चेदपि अंगुल्यवष्टमं कृत्वा पश्यति द्विचन्द्रः इत्येवं रूपेण ज्ञानम् आयाति तत्तु अनुवर्तते एव अतः तद्वक्ति वासनाकार्यं भेदज्ञानं छिन्नमूलम् अथ च अनुवर्तते इति बालिशभाषितं द्विचन्द्रज्ञानादौ बाधक
बाधकसन्निधामपि मिथ्याज्ञानहेतोः परमार्थतिमिरादिदोषस्य ज्ञानबाध्यत्वाभावेन अविनष्टत्वात् मिथ्याज्ञान अनुवृत्तिः। सत्यं द्विचन्द्रज्ञानमस्ति, तत्र मिथ्याज्ञानम् अनुवर्तते। तो मिथ्याज्ञान अनुवृत्तिः किमर्थं भवति इति तु द्रष्टव्यं। तत्र तद्वक्ति अत्र द्विचन्द्रज्ञानम् उत्पद्यते, तदा एकः चन्द्रः इति ज्ञानमस्त्येव तन्मातुः, तथापि एवं कृत्वा द्विचन्द्रज्ञानं प्राप्नोति। सत्यं मिथ्याज्ञानं तत् किमर्थम् अनुवर्तते इति चेत् सा यदा तिमिरं कल्पयति एवं कृत्वा, एवं करोति चेत् कश्चन अंधकारः आयाति। एवं अंधकारम् एकभागे आनयति, अपरभागे अंधकारः न गच्छति, न भवति, अतः तद् द्विचन्द्रज्ञानं भवति। एतद् दोषज्ञानम् एवमेव अस्ति खलु। एतद् दोषज्ञानस्य एषः दोषः, अङ्गुल्यवष्टम्भः दोषः, दोषः यावत् पर्यन्तम् अनुवर्तते तावत् पर्यन्तं तत्काले एव द्विचन्द्रज्ञानं भवति। तो दोषे सति भवत्येव। अतः स्पष्टयति मिथ्याज्ञान बाधकसन्निधामपि कुत्र अस्ति बाधिका? द्विचन्द्रज्ञानादौ तु बाधकसन्निधामपि मिथ्याज्ञानहेतोः परमार्थतिमिरादिदोषस्य ज्ञानबाध्यत्व अभावेन। पश्यतु, तिमिरदोषः ज्ञानेन बाध्यो नास्ति, अज्ञानमेव ज्ञानेन बाध्यम्। यदा तिमिरदोषः अङ्गुल्यवष्टेन उत्पद्यते तदानीं द्विचन्द्रज्ञानम् आयाति। दोषः अस्ति चेत् दोषस्य कार्यं तु द्विचन्द्रज्ञानं। दोषः कः? तिमिरदोषः। तिमिरदोषः कः? एवं क्रियते चेत् चक्षुषा एवं यदा अवष्टम्भः क्रियते तदानीं तिमिरदोषः आयाति, अतः द्वौ इत्येवं रूपेण दर्शनं भवति। कुछ लोगों को ऐसा करने का भी जरूरत नहीं है, मुझे सब दो दो दिखता है ऐसा बोलते हैं। सब दो दो दिखता है माने क्या है? उनको कुछ आंख में दोष आ गया। हमें ऐसा आंख में दोष कल्पना किया और उनको आंख में दोष ही आ गया। जब चश्मा ले लेते हैं तदानीं तु सः दोषः अपगतो भवति। तिमिरदोषस्य कारणेन द्विचन्द्रज्ञानं तत्र भवति, तत्तु स्पष्टम्। अतः वदति किमर्थमिति चेत् तिमिरदोषः परमार्थः, पारमार्थिकः, विद्यमानः, अविद्यमानः नास्ति, असत्यभूतः नास्ति। परमार्थतिमिरदोषस्य, परमार्थस्य इति चेत् विद्यमानस्य, प्रामाणिकस्य इत्यर्थः। प्रामाणिकस्य तिमिरादिदोषस्य दोषः यो वर्तते, सः दोषः ज्ञानेन बाध्यो नास्ति। ज्ञानेन बाध्यं किम् इति चेत् अज्ञानं। यद् अज्ञानम् उत्पन्नं तत् ज्ञानेन बाधितं भवति। एवं यदा दोषो भवति तदानीं तु द्विचन्द्रज्ञानं भवत्येव। परन्तु द्विचन्द्रज्ञानं तु अज्ञानमेव। अतः तत् एकज्ञानम् अस्ति खलु। चन्द्रः एकः इत्याकारकं प्रामाणिकं स्पष्टं ज्ञानम्, अनुभवात्मकं ज्ञानं पूर्वमेव निष्कृष्टरूपेण अवगतम्।
तत् पुनः स्मृतौ आयाति न एवं कृतं चेदपि दोषेण उत्पन्नः सः द्विचन्द्रज्ञानविशेषः चन्द्रज्ञानविषये तु एक एव चन्द्रः इत्याकारकः ज्ञानविशेषः एव प्रामाणिकः इत्येवं रूपेण अवजानाति। अतः द्विचन्द्रज्ञानस्य उदाहरणमादाय तदाधारेण ज्ञानम् आगतं चेदपि मिथ्याज्ञानम् अनुवर्तते पश्यन्तु इत्येवं रूपेण उपपादयितुं न शक्यते इति वक्तुः तात्पर्यम्। परमार्थतिमिरादिदोषस्य ज्ञानबाध्यत्वाभावेन अविनष्टत्वात् तिमिरोदिदोषः तु पारमार्थिकः सः ज्ञानेन नष्टो न भवति। सः यदा अङ्गुल्यवष्टम्ब निष्कासनं क्रियते तदानीमेव तिमिरदोषः अपगच्छति, ज्ञानेन तिमिरदोषः न गच्छति। अतः तिमिरदोषः यदा गच्छति नाम अङ्गुल्यवष्टम्बं यदा निराकरोति तदानीमेव एकचन्द्रज्ञानं भवति। अतः तिमिरदोषः ज्ञानेन बाध्यो नास्ति, अज्ञानमेव ज्ञानेन बाध्यम्। अतः मिथ्याज्ञानस्य तत्र अनुवृत्तिः भवति। एकचन्द्रः इत्याकारकस्पष्टं ज्ञानं वर्तते चेदपि एतादृश तिमिर उत्पादनेन द्विचन्द्रज्ञानं तत्र भवति इति तत्र विरोधो नास्ति। अतः सः दृष्टान्तः एतस्य कृते विरोधाय न भवति, अतः अविरुद्धः। प्रबलप्रमाणबाधितत्वेन भयादिकार्यं तु निवर्तते। प्रबलप्रमाणमायाति चेत् यथा शुक्तौ रज्जौ सर्पज्ञानं, रज्जौ सर्पज्ञानं भवति चेत् भीतो भवति। यदा प्रत्यक्षेण गत्वा हस्ते स्पर्शं कृत्वा एषा तु रज्जुरेव यदि ज्ञानं प्राप्नोति तदानीं या भीतिः पूर्वमासीत् सा निर्गता भवति। प्रबलेन दुर्बलस्य वादः। प्रत्यक्षेण यदि स्पष्टरूपेण इयं रज्जुः इति ज्ञानं प्राप्नोति तदानीं सर्पज्ञानम् अपगतम्, अतः भीतिरपि नष्टा एव। अतः वदति प्रबलप्रमाणबाधितत्वेन भयादिकार्यं निवर्तते। भयादिना यत् कार्यमासीत् भीत्या दौड़ते तो वो तो नहीं करेगा, भीत्यादिकं तु न भवत्येव, यतोहि स्पष्टरूपेण अवगच्छति। एवं एकः चन्द्रः इत्याकारकं तु स्पष्टं ज्ञानं वर्तते एव। अतः द्विचन्द्रज्ञानम् आयाति चेदपि तत् एकचन्द्रज्ञानस्य कृते बाधकं न भवति। कुतः? तत्तु प्रबलं, प्रबलरूपेण तत् एक एव चन्द्रः इत्येवं रूपेण वारं वारम् आलोक्य वारं वारम् अन्यैः दर्शितक्रमेण अन्यैः व्याख्यातक्रमेण च पुराणादीनां च सर्वेषाम् आलोकनेन ग्रह नक्षत्र तारामण्डलादि ज्ञानेन स्पष्टरूपेण अवगतवान् एक एव चन्द्रः इति। अतः अङ्गुल्यवष्टम्भेन केनचित् दोषकारणेन यत् द्विचन्द्रज्ञानं भवति तद् ज्ञानं कथमपि साधु न इति तु सः जानात्येव। अतः प्रबलप्रमाणबाधितत्वेन भयादिकार्यं तु निवर्तते।
प्रबलेन दुर्बलस्य बाधः इति न्यायात्। अपि च भेदवासना निरसनद्वारेण ज्ञानोत्पत्तिं ज्ञानोत्पत्तिं होइन ज्ञानोत्पत्तिम् अभ्युपगच्छता इति स्यात्। ज्ञानोत्पत्तिम् अभ्युपगच्छतां तत्र अकारः गतः ज्ञानोत्पत्तिम इति स्यात्। ज्ञानोत्पत्तिम् अभ्युपगच्छता अपोजिंग मिस्टेक म इति योजयन्तु तत्र। ज्ञानोत्पत्तिम् अभ्युपगच्छतां कदाचिदपि ज्ञानोत्पत्तिः न सेत्स्यति। भेदवासनायाः अनादिकालोपचितत्वेन अपरिमितात्मतत्त्ववत् अपरिमिततत्त्वात् तद् विरोधि भावनायाः तद्विरोधि भावनायाश्च अल्पत्वात् अनया तन्निरसन अनुपपत्तेः। भेदवासना न निरस्ता एवमेव वर्तते, तथापि अभेदज्ञानम् आगतम् इति वदन्ति चेत् तदानीं ज्ञानोत्पत्तिरेव न भवति। किमर्थमिति चेत् भेदज्ञानमेव न गतं, कुतः वासना एवमेव अस्ति। अतः भेदज्ञानं तदानीमेव नष्टं भवति यदा च सवासनं तद्गच्छति। वासना एवमेव भवति चेत् भेदज्ञानमपि न नष्टम्। अतः ज्ञानमेव नोत्पन्नम् इत्यर्थः। अतः भेदवासना ही नहीं नष्ट हुए, वो ऐसा ही कंटिन्यू है, तो भी ज्ञान से अज्ञान का निवृत्ति हो गया ऐसा जो बोलते हैं वो अज्ञान का निवृत्ति हुआ ही नहीं। यतोहि अज्ञानस्य मूलं भेदवासना सा तु एवमेव अस्ति। अतः कदाचिदपि ज्ञानोत्पत्तिः न सेत्स्यति भेदवासनायाः अनादिकालोपचितत्वेन अपरिमितत्वात् तद्विरोधा भावना तद्विरोधि भावनायाश्च अल्पत्वात् तन्निरसनानुपपत्तेः। यतोहि भेदज्ञानं तु अनादिकाल भेदवासना तु अनादिकालात् वर्तते। अनादिकालात् वर्तते इति चेत् तस्य नाशे एव नास्ति इत्यर्थः। अनादिकालात् भेदवासना अस्ति इति चेत् इदानीम् आगतं ज्ञानं तस्य नाशकं कथं भवति? किमर्थमिति चेत् भेदवासना तु अनादिकालात् अस्ति, अतः अपरिमिता अधिका। अधिकादधिकभेदवासना अल्पेन ज्ञानेन अभेदज्ञानेन नष्टमेव न भवति। अतः तत् स्पष्टयन्ति भेदवासनायाः अनादिकाल उपचितत्वेन अपरिमितत्वात् तद्विरोधी भावनायाश्च अल्पत्वात्। तद्विरोधी अभेदभावना, भेदभावना सा तु अल्पा। तद्विरोधी भेदवासनायाश्च अल्पत्वात् तद्विरोधी भावनायाश्च, नाम अभेदज्ञानापेक्षया भेदज्ञानापेक्षया अभेदज्ञानम् अल्पम्। यतोहि भेदज्ञानम् अनादिकालात् वर्तते, इदन्तु इदानीम् आगतम्। अतः भेदवासनायाः अनादिकालोपचितत्वेन अपरिमितत्वात् तद्विरोधि भावनायाश्च अल्पत्वात् अनया तन्निरसन अनुपपत्तेः। नाम
ज्ञानेन अज्ञानस्य निराशो भवति इत्येव वक्तुं न शक्यते। यतोहि अज्ञानस्य निवृत्तिः ज्ञानात् भवेत्, परन्तु ज्ञानस्य मूलं तु वासना, अज्ञानस्य मूलं तु वासना। ज्ञानेन अज्ञानस्य निवृत्तिः भवेत् इति वक्तव्यं, परन्तु अज्ञानस्य मूलं वासना। तर्हि सा वासना एव नष्टा न भवति, तर्हि एतेषां मुक्तिरेव न सेत्स्यति। अतः भेदवासनायाः अनादिकालोपचितत्वेन अपरिमितत्वात् अधिकादधिकत्वात् तद्विरोधिभावनायाश्च अल्पत्वात् तद् अनादिकालेन अस्ति, तद्विरुद्ध ऐक्यज्ञानं तु इदानीमस्ति। अतः अविद्यानिवृत्तिरेव न भवति। एकः दोषः, प्रथमः दोषः अविद्यानिवृत्त्यनुपपत्तेः। अज्ञान निवृत्त होगा तो ही ना मोक्षः। अज्ञान निवृत्तमेव न भवति, यतो हि वासना अस्ति। वासना तो अनादिकाल का है, नित्य है। तो वासनायाः एव नाशः न भवति चेत् अज्ञानं निवृत्तं न भवति इत्यर्थः। तर्हि मोक्ष एव न। तद्विरोधि भावनायाश्च अल्पत्वात् अनेया नाम अविद्यया तन्निरसन अनुपपत्तेः। अनया विद्यया तन्निरसन अनुपपत्तेः अज्ञान निरसन अनुपपत्तेः इत्यर्थः। अतः वाक्यार्थज्ञानात् अन्यदेव किमपि, वाक्यार्थज्ञानात् मोक्षः न भवितुमर्हति, वाक्यार्थज्ञानमात्रात् न भवितुमर्हति। ज्ञानापेक्षया अन्यदेव किमपि किम्? उपासन रूपं ज्ञानं। केवलं पदपदार्थज्ञानेन न भवति, अपि उपासन रूपज्ञानेन भवति इत्यर्थः। तदुपासनं कीदृशं भवितव्यम् इति चेत् अनन्तरं चतुर्थे अध्याये वक्ष्यति। ब्रह्मवेद ब्रह्मैव भवति, तत्त्वमसि श्वेतकेतो अहं ब्रह्मास्मि। तदेव वक्ति अत्र। वाक्यार्थज्ञानात् अन्यदेव किमपि तत्कृते साधनं वक्तव्यं। ब्रह्मवेद ब्रह्मैव भवति इत्युक्तं, तत्र वेदनं केवलं ज्ञानं न भवितुमर्हति। तत्तु ज्ञानं इत्येवं रूपेण विद्यमानेन अज्ञानस्य निवृत्तिर्भवति इति ध्यान उपासनमेव वक्तव्यं, केवलं पदपदार्थज्ञानं न वक्तव्यम्। उपासनरूपमेव ज्ञानं तद् वेदान्तिभिरेव उच्यते, वेदान्तशास्त्रे एव उच्यते। तदर्थमेव सा इत्यर्थः। तथा च श्रुतिः विज्ञाय प्रज्ञां कुर्वीत, स्पष्टमस्ति। विज्ञाय प्रज्ञां कुर्वीत इति वदति। ज्ञात्वा ज्ञात्वा तद्ज्ञाने प्रकृष्टतानेय विज्ञाय प्रज्ञां कुर्वीत इति। जान लो और जानने के बाद पूर्ण रूप में उसमें परामर्श करके अच्छी तरह से विवेक के साथ स्पष्ट प्रतिपत्ति प्राप्त कर लेना। तो कैसे होगा? वारं वारं अभ्यासेनैव भवति। विज्ञाय प्रज्ञां कुर्वीत, अनुविद्य विजानाति, अनुसृत्य वेदनम् अनुवेदनम्।
अनुवेदनं कृत्वा एव विशिष्टज्ञानं प्राप्नोति। वारं वारं चिन्तनं कृत्वा एव स्पष्टज्ञानं प्राप्नोति। अतः अनुवेदनमेव अपेक्षितं। तत्र अनुवेदनमेव उपासनम्, अनुवेदनमेव ध्यानम्। ओमित्येव आत्मानं ध्यायथा इति उक्तम्। ओंकारेणैव प्रणवेनैव आत्मनः ध्यानं कुर्वीत। प्रणवेन ध्यानम् इत्यायाति चेत् तदुपासनं ज्ञानरूपं कथं वा भवितुमर्हति। अग्रे अपि वक्ति कठोपनिषदि, मृत्युमुखात् मुच्यते प्रमुच्यते कः तद्ब्रह्मतत्त्वस्य निचाय्येन इत्यर्थः। निचाय्यः निचाय्य निशेषेण ध्यात्वा चित्वा चयनं। परमपुरुषस्य चयनं निशेषेण कर्तव्यम्। निचाय्य निशेषेण ध्यात्वा इत्यर्थः। नितरां ध्यात्वा। नितरां ध्यात्वा एव मृत्योः परस्तात् मोक्षं प्राप्नोति। आत्मानमेव लोकमुपासीत बृहदारण्यकोपनिषद्वचनम्। आत्मा लोकम् आत्मानमेव उपासीत परमपुरुषस्यैव इत्येवं रूपेण चित्वा उपासनं कुर्वीत। अतोऽप्यग्रे आत्मानमेव लोकमुपासीत आत्मा वा अरे द्रष्टव्यः श्रोतव्यो मन्तव्यो निदिध्यासितव्यः। निदिध्यासितव्यः निदिध्यानं प्रोक्तं। ध्यानं निदिध्यासितव्यः इति तत्र आदेशः विधिः अस्ति। तव्यत्तव्यानीयरः अनीयर तव्यप्रत्ययः विधिबोधकः प्रत्ययः। विजिज्ञासितव्यः इति निदिध्यासितव्यः इति। सोन्वेष्टव्यः स विजिज्ञासितव्यः सः अन्वेष्टव्यः। अन्वेषणं कथं? प्रमाणैः एव। प्रमाणैः नाम पुराणेतिहासादिभिः निखिलैः प्रमाणैः सः वेदनीयः। अतः सर्वत्रापि स्पष्टरूपेण ज्ञानं विधीयते इति चेत् उपासनमेव विधीयते, केवलं ज्ञानं न। केवलेन ज्ञानेन अज्ञानस्य निवृत्तिर्न भवति। केवलेन ज्ञानेन केवले बाधज्ञानं न निवर्तते। यथा सोन्वेष्टव्यः स विजिज्ञासितव्यः। अत्र स्पष्टयन्ति अत्र निदिध्यासितव्यः इत्यादिना ऐकार्थ्यात् अनुविद्य विजानाति विज्ञाय प्रज्ञां कुर्वीत। सर्वत्रापि विज्ञाय प्रज्ञाम् अनुविद्य विजाननम्। सर्वत्रापि एकरीत्या अनुस्यूतरूपेण उपपादनम्। वाक्यार्थज्ञानस्य ध्यानोपकारकत्वात्। वाक्यार्थज्ञानम् अपेक्षितं। वाक्यार्थज्ञानेन ध्यानं कृत्वा एव तं प्राप्नोति, केवलं वाक्यार्थज्ञानेन न।
अतः वाक्यार्थज्ञानस्य ज्ञानोपकारकत्वात् वाक्यार्थज्ञानं ज्ञानस्य कृते उपकारकम् अथवा वाक्यार्थज्ञानमेव ज्ञानं तु न। अनुविद्य विज्ञाय अनूद्य प्रज्ञां कुर्वीत विजानाति एते सर्वेपि शब्दाः ज्ञानस्यैव अर्थतत्त्वं ब्रुवन्ति। तर्हि श्रोतव्यः इत्युक्तं श्रोतव्यः नाम मन्तव्यः निदिध्यासितव्यः इत्युक्तं तत्र निदिध्यासः नाम ध्यानं तदेव ध्यानं इति चेत् सततम् अनुसन्धानं। तर्हि तादृशं सततम् अनुसन्धानं कदा भवति कथं भवति इति चेत् तत्कृते साधनानि प्रोक्तानि श्रवणं मननम् इति। निदिध्यासनं तत्कृते एव भवति यः मनुते मननं करोति। मननमेव नास्ति चेत् निःशेषणध्यानं न भवति। अतः निदिध्यासनस्य कृते कारणभूतं मननं मननस्य कृतेपि कारणभूतं तु श्रवणम्। अतः तत् स्पष्टयन्ति। यौ शब्दः श्रोतव्यः इति अनुवादः स्वाध्यायस्य अर्थपरत्वेन अधीतवेदः मुमुक्षुः पुरुषः प्रयोजनवदर्थावबोधितदर्शनात् निर्णयाय स्वयमेव श्रवणे प्रवर्तते इति श्रवणस्य प्राप्तत्वात्। श्रवणस्य प्राप्तत्वात् श्रवणप्रतिष्ठार्थत्वान् मननस्य मन्तव्यः इति अनुवादः। तस्मात् ध्यानमेव विधीयते। तत्र श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इत्येतस्मिन् वाक्ये श्रवणमनननिदिध्यासनानि त्रीण्यपि न विधीयन्ते। तत्र विधीयन्ते केवलं ध्यानमेव निदिध्यासितव्यः इति। निदिध्यासने ध्यानं कथं भवति इति चेत् मनने कृते भवति। अतः मननं कर्तव्यं। मननं तत् कस्य कृते भवति यः शृणोति तत्कृते एव भवति। भवद्भिः ब्रह्मसूत्र ब्रह्मजिज्ञासा इत्याकारकसूत्रमेव न श्रुतं चेत् तद्विषये मननमपि न भवति निदिध्यासनमपि न भवति नाम ध्यानमपि न भवति इत्यर्थः। अतः मननं यः करोति तत्कृते एव ध्यानं मननं तत्कृते एव प्रतिष्ठितं भवति यः सम्यक् शृणोति। इसलिए बोलते हैं ना कुछ गलत बोले तो आपका चिंतन गलत है क्योंकि आपने तब बताया था उस समय में अच्छी तरह से नहीं सुने। श्रवणं समीचीनं नास्ति अतः भवदीयं मननमपि समीचीनं नास्ति अतः पुनरुपपादनवेलायां दोषः कृतः। ध्यानं तत्कृते एव भवति यः मननं कृतवान्। मननं तत्कृते एव योग्यरूपेण भवति यः शृणोति इत्यर्थः। अतः श्रवणम् एवञ्च मननम् उभयमपि अत्र अनुवादरूपेण भवति। श्रवणमननयोः विधानं नास्ति अत्र। अप्राप्तप्रापको विधिः खलु। श्रवणं तु पूर्वमेव प्राप्तं स्यात् मननमपि पूर्वमेव प्राप्तं स्यात्। अतः विधानं श्रवणमननयोः न निदिध्यासनस्यैव विधिः अत्र तदुपकारकत्वेन उच्यमानम् इदं मननं
तदुपकारकत्वेन रूपेण उच्यमानं श्रवणं एतदुभयमपि इत्यर्थः। अनुवादरूपेणैव विद्यमानं, विधिरूपेण विद्यमानं नास्ति। अप्राप्तस्य प्रापको नास्ति, प्राप्तस्यैव प्रतिपादनम् इत्यर्थः। ओके, अतः तस्मात् ध्यानमेव विधीयते। ध्यानमेव विधीयते इति कथं निर्णीयते इति चेत् आवृत्तिरसकृदुपदेशात् चतुर्थाध्याये प्रथमपादे प्रथमं सूत्रम्। आवृत्तिः असकृदुपदेशात् आवृत्तिः एव भवेत् ध्यानमिति चेत्, एकवारं ज्ञातवान् चेत् तेन ध्यानं न भवति। ध्यानम् इति चेत् तत् असकृत् एव। कथं ज्ञायते? उपदेशात्, श्रुतेः इत्यर्थः। उत्तमवदति श्रुतिः ध्यायीत इत्येव वदति। वक्ष्यति च आवृत्तिरसकृदुपदेशात् इति वक्ष्यति अग्रे चतुर्थाध्याये। अतः अत्र अविद्यायाः अविद्या इत्येवं रूपेण उच्यमानस्वरूपविशेषः एव क्षम्यताम्। अतः अत्र स्पष्टरूपेण ध्यानस्यैव विधानं वर्तते, न तु श्रवणमनननिदिध्यासनानां त्रयाणां। विधिस्तु ध्यानस्यैव तत्कृते उपकारकरूपेण विद्यमान मननश्रवणयोः अनुवादः एव। श्रवणं कथमनुवादः इति चेत् तद्भक्ति स्वाध्यायो अध्येतव्यः इति तस्य श्रवणस्य विधिः। प्राप्तस्य पुनः कथनमनुवादः। अप्राप्तस्य प्रापकः विधिः भवति, प्राप्तस्य वचनम अनुवादः। हम एक बार जान लिए उसको ही फिर बोलेंगे तो वो अनुवाद कर रहे हैं, ऐसा ही बोलते हैं। जो नया बोलते हैं तो एक नया तरीका है, उनका विधान अच्छा है, देखेंगे उनका विधान ऐसा आया तो पहले कहीं नहीं सुना ऐसा है। अतः अप्राप्तस्य प्रापकः विधिः एव विधिर्भवति, अप्राप्तस्य प्रापकः एव। अतः श्रवणमननयोः अनुवादरूपत्वात् निदिध्यासनमेव विधीयते। एवञ्च मननमपि कथम् अनुवादः इति चेत् मननम् इत्याकारकं श्रवणप्राप्तत्वात्, श्रवणप्रतिष्ठार्थत्वात्। श्रवणं तदानीमेव स्थिरं भवति यदा मननं करोति। श्रुतं स्थिरं भवति इति चेत् वारं वारं तस्य मननं करोति, युक्तिभिः पूर्णरूपेण परिशीलनं करोति। इसको थोड़ा अच्छी तरह से समझ लो, क्योंकि ये मुझे मन में रहना है, याद में। तो अच्छी तरह से समझ लो ऐसा बोल दिया तो उसको श्रवण का प्रतिष्ठा करना है। इसलिए मननमपि श्रवणमभूत् अर्थात् सिद्ध्यति। हमने वेद सुन लिया तो उसका अर्थानुसंधान में प्रवृत्ति स्वतः एव प्रवर्तते, उसके लिए विधि का जरूरत नहीं है। परंतु आजकल घर में ऐसा भी होता है, पढ़ो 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 ऐसा बार बार बोलते ही रहते। किमर्थमिति चेत् उसका श्रवण अच्छा नहीं हुआ है। श्रवण अच्छा हो गया हो तो स्वयं प्रवर्तते। हमारे लिए वेदाध्ययन का, वेद का अर्थानुसंधान में प्रवृत्ति इसलिए नहीं होता है क्योंकि हमने श्रवण अच्छी तरह से नहीं किया, नाम अंग के साथ नहीं किया। अंगादिभिः सह वेदस्य अध्ययनं कृतं चेत् स्वतः एव आपातप्रतीतिः वर्तते खलु, अतः तत्र एषः प्रवृत्तो भवति।
अतः श्रवणस्य श्रुतस्य अर्थस्य प्रतिष्ठा मननेन भवति। अतः श्रवणमननयोः विधानं नास्ति, अपि तु निधिध्यासनस्य उपासनस्यैव विधिः। उपासनस्य विधिः ध्यायीता इत्येवं रूपेण करोति। बहुत्र सर्वत्रापि ध्यानं वेद इत्यादि रूपेण विद्यमानत्वात् तत्सर्वं समानमेव अत्र निधिध्यासनमेव विधीयते इत्यर्थः इति। अग्रे ध्यानं कथं वेदनम् इत्याकारकविषये स्पष्टम् उपपादनं करोति। तदर्थं प्रमाणमपि दर्शयति। तत् कथमिति पश्यामः। कुछ पूछना है तो पूछ सकते हैं। तो हो गया, उसको पूछ लीजिए, प्रिंट आउट निकाल दें। हो गया उनका, स्वीकार कर लिया। हाँ, साइन कर दिया। कौन चिंतन? हाँ, तो वहाँ कुछ निकला वहां जाने के बाद। हाँ, यही है ना आपने दिया था वो 16 का है। 16 का है और ये 9 का है। 16 का है और एक बार देखो। हाँ, देखना अच्छा है क्योंकि प्रिंट लगने के बाद हमारे हाथ में कुछ नहीं, पहले कुछ भी